अथ नीराजनम् ओम सम्राजं च विराजं चाभिश्रीर्याचनो गृहे लक्ष्मीराष्ट्रस्य जामुखे तजामासं सृजामसि सन्ततश्रीरस्तु समस्त सन्मङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु आदिपूज्याय देवाजातन्तमोदकधारिणे वल्लभा प्राणकान्ताय श्रीगणेशाय मङ्गलं महागणाधिपतये नमः आनन्दसुन्दरमङ्गलकर्पूरदिव्यनीराजनं दर्शयामि नीराजनानन्तरम् आचमनीं तपक्वयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव जय गणेश महाराज की ओम सुमुखश्चैकदन्तस्य कपिलो गजकर्णकः ममगेतर्गणाध्यक्षः पालचन्द्रो गजाननः षोडशैतानि नामानि ये पठे शृणुयादपि सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा महागणाधिपतये नमः पादारविन्दयोः